माँ लक्ष्मी का यह मंत्र बजाकर छोड़ भी दिया तो करोड़ों की धन वर्षा से आपका घर धन दौलत से इतना भर जाएगा कि गरीबी हमेशा के लिए भाग जाएगी। जैसा कि शास्त्रों में कहा गया है, जहाँ लक्ष्मी का वास होता है वहाँ दरिद्रता प्रवेश ही नहीं कर पाती है, क्योंकि माँ लक्ष्मी समुद्र मंथन से प्रकट हुई थी और तभी से उन्हें समृद्धि, ऐश्वर्य और धन की अधिष्ठात्री देवी माना गया है। भक्तों, जो भी भक्त श्रद्धा से उनका स्मरण करता है उसके घर में धन की वर्षा होना उतना ही निश्चित है जितना सूरज का हर दिन उगना, क्योंकि गरीबी कोई शत्रु नहीं बल्कि एक परछाई है। और जैसे ही माँ लक्ष्मी का प्रकाश आपके जीवन में उतरता है, यह परछाई स्वयं भाग जाती है। इस मंत्र की सबसे बड़ी शक्ति यह है कि यह सिर्फ धन ही नहीं देता है बल्कि दरिद्रता का अंत कर अस्थायी अमीरी का मार्ग खोलता है। भक्तों, इसलिए अगर आप भी अपने घर में करोड़ों की धन दौलत के साथ माँ लक्ष्मी को बुलाना चाहते हैं तो माँ लक्ष्मी का ध्यान करते हुए इस मंत्र उच्चारण पाठ को बजाकर संख्या के अनुसार पूरा 108 बार सुने। माता लक्ष्मी की कृपा आपको अभी से प्राप्त होने लगेगी। भक्तों, सच्चे मन और पूरी श्रद्धा से पूरा श्रवण करें। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्व काम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन संपदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्व काम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन संपदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्व काम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन संपदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्व काम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन संपदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्व काम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन संपदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्व काम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन संपदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्व काम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन संपदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्व काम प्रदां देवीं सर्वदुःख निवारिणीं
सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा।
कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा।
कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं
सा मे ददातु सम्पन्नम् सौख्यम् च धन सम्पदः कीर्तिम् यशः समृद्धिम् च जीवनम् मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतम् मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन सम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतम् मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन सम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतम् मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन सम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतम् मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन सम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतम् मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन सम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतम् मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन सम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतम् मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन सम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतम् मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन सम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतम् मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन सम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतम् मम प्रयच्छ स्वाहा।
कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा।
कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ
श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा।
कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ
श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन संपदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन संपदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन संपदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन संपदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन संपदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन संपदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन संपदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन संपदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन संपदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा।
कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरणभूषितां सर्वकामप्रदां देवीं सर्वदुःखनिवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धनसम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ
श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन सम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन सम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन सम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन सम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन सम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। कमलासनां महालक्ष्मीं स्वर्णाभरण भूषितां सर्वकाम प्रदां देवीं सर्वदुःख निवारिणीं सा मे ददातु सम्पन्नं सौख्यं च धन सम्पदः कीर्तिं यशः समृद्धिं च जीवनं मे सुखप्रदम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै कोटि धन समृद्ध्यै द्रुतं मम प्रयच्छ स्वाहा। अगर आप जीवन भर अपार धन दौलत से परिपूर्ण रहना चाहते हैं तो आप अपना कर्म सही रखें और 11, 21, 51 या 108 दिन तक जब भी आपको समय मिले इस मंत्र उच्चारण पाठ को बजाकर पूरा श्रवण करें। मंत्र को लाइक, वीडियो को शेयर करें और अगर आप इस दरबार में पहली बार आए हैं तो चैनल को सब्सक्राइब करके इस दरबार की घंटी को एक बार जरूर बजा दें। भक्तों, धैर्य रखें, आपकी सभी मनोकामनाओं की पूर्ति बहुत जल्द होगी।